राधा भगिनी, भवती कथमस्ति? Yeah, now मेघा recording is going on. सरस्वती वंदना मया स्थापिता। अस्तु। अहं वदामि वा? हाँ, भवती वदतु। या कुन्देनु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमा आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं अभयदाम् जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। नमो नमः सर्वेभ्यः। महोदय भवान् म्यूट् मध्ये अस्ति महोदय। हाँ न श्रूयते किमपि। अस्तु, पुनः वदामि। अहं गतवर्गे पठामि वा महोदय? अहं पठामि, इदानीम् आवश्यकता अस्ति। न महोदय, भवता एव गतवर्गे पठितुम् इच्छति चेत् पठतु। अस्तु महोदय। सोऽहमाजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् अनाकरवर्त्मनाम्
यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां त्यागाय समृद्धार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृद्धीनां योगेनान्ते तनुद्यजां रघुणाम् अन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। बहु उत्तमं भगिनी, धन्यवादः। धन्यवादः। इदानीं पञ्चमः श्लोकः आरभ्य नवमश्लोकपर्यन्तम् एकस्य कुलकस्य अध्ययनम् अस्माभिः कृतम्। अस्मिन् कुलके एकेनैव क्रियापदेन पञ्चानां श्लोकानाम् अन्वयः भवति। रघुणाम् अन्वयं वक्ष्ये इति वक्ष्ये इति अस्माभिः स्वीकर्तव्यम्। वक्ष्ये इति क्रियापदमस्ति। पञ्चषु श्लोकेषु वयं रघुणाम् अन्वयं वक्ष्ये इति वयं स्थापयामः। तेन अपि वयम् अन्वयः कर्तुं शक्नुमः। अस्तु, अस्माभिः पूर्वं कृतम्, अतः पूर्वम् अहं न करोमि। दशमे श्लोके वयं किं कुर्मः इति वयम् इदानीं गच्छामः, तं प्रति गच्छामः। कालिदासेन पूर्वम् उक्तं, स्वकीयं विषये उक्तं, अहं मन्दबुद्धिः अस्मि, अहं तितिर्षु अस्मि। अनन्तरं पञ्चमश्लोक आरभ्य नवमश्लोकं पर्यन्तं रघवः कीदृशाः आसन् तस्मिन् विषये सः वदति। इदानीं तस्य प्रबन्धः, कवि यः प्रबन्धः लेखितुं गच्छति, तं प्रबन्धं के पठेयुः, के श्रोतारः भवन्ति वा वक्ता भवन्ति ते तस्मिन् विषये एतस्मिन् श्लोके वदति। अहं वदामि, द्विवारम् अहं श्लोकं गायामि। तं सन्तश्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञो विशुद्धिश्यामि कापि वा। तं सन्तश्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञो विशुद्धिश्यामि कापि वा। तत्र किं वदति, मम अयं प्रबन्धः के पठितुम् अर्हन्ति एतस्मिन् विषये सः वदति। अत्र ध्यानेन पश्यन्तु, तम् इति लिखितमस्ति, न तु तत्। काव्यम् इति तेन न उक्तं, प्रबन्धः इति सः वदति, पुल्लिङ्गशब्दस्य प्रयोगः। तं प्रबन्धं के पठेयुः एते अस्मिन् श्लोके वदति। तदसत् व्यक्तिहेतवः, ये सन्तजनाः, ये सज्जनाः सन्ति, ते एव श्रोतारः भवितुम् अर्हति। सत् च असत् च अनयोः भेद कर्तुं सक्षमाः ये जनाः सन्ति, ते श्रोतारः भवितुम् अर्हति। तं सन्तः श्रोतुम् अर्हन्ति सद्व्यक्तिहेतवः। इदानीं सत् च असत् च सदसति। इदानीं सदसत्तोः व्यक्तिः अस्मिन् श्लोके विभागः, भेदः कर्तुं शक्नुवन्ति, ते सदसति व्यक्तिहेतवः। हेतव इत्युक्ते कर्ता अत्र अस्ति। ये जनाः गुण वा दुर्गुणविषये भेद कर्तुं शक्नुवन्ति वा सत् च असत् च अनयोः भेद कर्तुं शक्नुवन्ति, ते एव मम प्रबन्धं पठेयुः इति सः वदति।
सः अत्र न वदति यत् केवल वैयाकरणाः एव पठेयुः वा पण्डिताः एव पठेयुः। सः न वदति केवल सन्तजनाः एव पठेयुः। संस्कृतभाषायाम् एकः शब्दः अस्ति सुहृदयाः। सुहृदया इत्युक्ते ये साहित्यम् अवगन्तुं सम्यक् रीत्या अवगन्तुं शक्नुवन्ति। तेभ्यः ये काव्यानि सन्ति तेभ्यः रसास्वादनं कर्तुं शक्नुवन्ति। अतः सहृदयाः एव मम प्रबन्धः पठेयुः इति कवेः इच्छा अस्ति। एकम् उदाहरणेन सः अत्र दर्शयति। हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः श्यामिकाभिव इति सः वदति। हेम इति सुवर्णः अशुद्धः अस्ति वा शुद्धः अस्ति कथं वयं जानीमः? अग्नौ यदा वयम् अग्नौ क्षिपामः तथा एव वयं तस्मिन् ये अशुद्धयः सन्ति तस्मिन् पृथक्करणं कर्तुं शक्नुमः। ये स्वर्णकारः अस्ति ते सम्यक् रीत्या तस्य यत् कोऽपि विशुद्धिः अस्ति ते सम्यक् रीत्या पृथक् कर्तुं शक्नुवन्ति। अतः हेम्नः संलक्ष्यते इत्युक्ते ज्ञायते। हेम्नः विशुद्धिः वा श्यामिका इत्युक्ते दोषः किञ्चित् मिश्रणम् अपि अस्ति चेत् ज्ञातुं शक्नुवन्ति। परन्तु कथं ज्ञातुं शक्नोति? अग्निना ज्ञातुं शक्नोति। अग्निः प्रमाणभूतः भवति। यथा अग्निः प्रमाणभूतः अस्ति यत् अयं इदं हेम शुद्धः अस्ति वा अशुद्धः अस्ति, तद्वदेव मम अयं प्रबन्धः शुद्धः अस्ति न वा इति ये सन्तमहाजनाः ये सन्तजनाः अस्ति शुद्धमनाः सन्ति ते एव वक्तुं शक्नुवन्ति। यथा वयं बाक्स् आफीस् माध्यमेन यत् कोऽपि चलच्चित्रं वयं पश्यामः खलु, तत्र बाक्स् आफीस् हिट् भवति, तस्य चलच्चित्रं बहु सम्यक् अस्ति, सर्वे गच्छन्ति द्रष्टुं। परन्तु यदा फ्लॉप भवन्ति तर्हि किं भवति? न कोऽपि गन्तुम् इच्छति। तादृशमेव अत्र तत् व्यक्ति ये व्यक्तयः सन्ति ते एव पुनः पुनः यदा ते पठन्ति चेत् मम प्रबन्धस्य गुणवत्ता कथम् अस्ति इति एतस्मिन् विषये ते चर्चां कर्तुं शक्नुवन्ति। तथा च मम प्रबन्धः सम्यक् अस्ति न वा इति ते वक्तुं शक्नुवन्ति वा वक्तुं पारयन्ति। बहु सम्यक् उदाहरणेन सः एव वदति, हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः श्यामिकाभिव। हेम्नः सुवर्णस्य विशुद्धिः अथवा श्यामिका यत् कोऽपि किमपि तत्र धातोः मिश्रणम् अस्ति न वा इति वयं कथं जानीमः? अग्निना एव ज्ञातुं समर्थाः वयं भवामः खलु। तत्र यथा अग्नि एव तस्य परीक्षा कर्तुं शक्नोति, तादृशमेव व्यक्तिः ये सन्ति ते एव मम प्रबन्धस्य परीक्षां कर्तुं शक्नुवन्ति। एतस्य श्लोकस्य अयम् अर्थः। संलक्ष्यते इदानीं इत्युक्ते किं महोदय? संलक्ष्यते इत्युक्ते ज्ञायते। कथं ज्ञायते? धातु लक्ष्य धातु महोदय। सम् उपसर्गेण तः लक्ष्य धातु कर्मणि प्रयोगः। नाट् आत्मनेपदी धातु। न कर्मणि प्रयोगः। अस्तु, तं सन्तः। इदानीं दीपक महोदय पदविच्छेदं कर्तुं शक्नोति वा? पदच्छेदः तथा सन्धिः। तं सन्तः श्रोतुम् अर्हन्ति। सत् असत् असत् व्यक्तिहेतवः हेम्नः हेम्नस् संलक्ष्यते हि अग्नौ विशुद्धिः श्यामिका अपि वा। उत्तमं। सदसद्व्यक्तिहेतवः समस्तपदमस्ति, अस्य पदच्छेदः न करणीयः। तं सन्तः श्रोतुम् अर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते
हि अग्नौ विशुद्धिः श्यामिका अपि वा। इदानीं सन्धयः दीपक महोदय। किं सन्धि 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 किमपि दृश्यते वा? सन्धि सन्धयः अस्ति वा? महाकाव्यम् अनुनासिक रघु महाकाव्यं कुत्र अस्ति? अत्र न, तं न, सन्तः श्रोतुम् तम अर्हन्ति। तम अनुनासिक सन्तः श्रोतुम् अर्हन्ति सत् असत् व्यक्ति हेतवः हेम्नस् संलक्ष्यते हेम्नस् नास्ति। हि अग्नौ। किमर्थं हेम्नस्? स अस्ति न तत्पश्चात् विसर्ग पश्चात्। न तर्हि सन्धेः नाम किम्? ऋकार स्मृतम् सन् तं सन्तः श्रोतुम् अर्हन्ति। सन्तः श्रोतुम्। विसर्गस्य किं भवति? विसर्गस्य सकार अनन्तरं श्चुत्वम्। संलक्ष्यते हि अग्नौ। न सद सद व्यक्ति हेतव। सत् असत् असत् व्यक्ति हेतवः उत्तमम्। हेम्नः हेम्नस् संलक्ष्यते हेम्नस् हि अग्नौ हा विशुद्धिः श्यामिका अपि वा। ह्यग्नौ का संधि? हि अग्नौ संधि का नाम किम? संदेह नाम गणसन्धि महोदय। इको यण् अन्य कोऽपि मा वदतु कृपया। इको यणस् इति तु सूत्रमस्ति। संदेह नाम किम? यण् सन्धि। संलक्ष्यते ह्यग्नौ विशुद्धि श्यामिका। अनयोः मध्ये अपि संधि भवितुम् अर्हति। विशुद्धिः श्यामिका वदति। विशुद्धिः समानमेव। हाँ, विशुद्धिः श्यामिका। ससजुषोरुः कुत्र ससजुषोरुः आगतः अत्र? ऋकार भवति। विसर्गस्य तथापि सत्वम् अनन्तरं श्चुत्वम्। अहं वक्तुं न शक्नोमि। न, विसर्गस्य सत्वम् अनन्तरं श्चुत्वम्। श्यामिका अपि वदतु सन्ति। परवर्ण। हाँ, परन्तु सन्धेः नाम किम्? श्यामिका अपि। हाँ, श्यामिका अपि। हाँ, नाम किम्? सन्धेः नाम अन्य कोऽपि मा वदतु। पररूप सन्धि। न। पश्यतु, पुनः चिन्तयतु। भवान् सम्यक् जानाति, इदानीं मनसि न आगच्छति, परन्तु कथं पूर्वरूप? स्वरसन्धि। भवान् साहाय्यं करोतु। न, श्यामिका अपि इत्युक्ते केवलम् अस्य अवग्रह अस्ति, केवलम् अकार अस्ति चेदेव विसर्ग अत्र अवग्रह दीयते। सम्यक् अस्ति, बरोबर। परन्तु अत्र सवर्ण दीर्घसन्धि एव अस्ति। यथा वयं कुत्रापि अवग्रह चिह्नं पश्यामः चेत् पूर्वरूप संधि एव भवेत् इति आवश्यकता नास्ति। यदा एकम् अवग्रह चिह्नम् अस्ति चेत् ह्रस्व आकार भवति, चिह्नद्वयं भवति चेत् आकार भवति। आकार भवति, एकम् अस्ति चेत् ह्रस्व आकार भवति। Then why they are using that avagraha chinna Mahodaya? It is optional. It is optional. Okay. यदा श्यामिका आगच्छति, एकदम पदं स्वीकरोतु। श्यामिका आगच्छति, यदा किमपि अस्ति, कस्यापि नाम श्यामिका अस्ति, श्यामिका आगच्छति, यदा वयं
तस्मात् तयोः मध्ये सन्धि कुर्मः चेत् किं भवति? श्यामिका गच्छति भवितुम् अर्हति? लिखन्तु श्यामिका आगच्छति। का आ अनयोः मध्ये सवर्णदीर्घसन्धि भवति खलु? हाँ तर्हि श्यामिका गच्छति एव भवेत्। परन्तु वयं कथं जानीमः श्यामिका आगच्छति न गच्छति? अवग्रह सहायेन अवग्रहेण सहायेन वयं कर्तुं शक्नुमः। धन्यवाद। एतस्मात् कारणात् एव मया उक्तं यत् की का सन्धिः अस्ति। अत्र तु वयं द्रष्टुं शक्नुमः यत् सवर्णदीर्घसन्धिः विद्यमानः अस्ति, परन्तु तस्मिन्नेव किमर्थं अवग्रहस्य उपयोगः प्रयोजनं क्रियते किमर्थमस्ति चेत् इति वयं ज्ञातुं शक्नुमः। अस्तु, महोदय प्रश्नः? सदसत् व्यक्ति हेतवः दट्स् जश्वसन्ति भवितुमर्हति। हा, सत् असत् जस्त्वसन्धिः भवति। सत् असत् जस्त्वसन्धिः भवति एंड सल्लक्ष्यते अपि परसवर्णसन्धि सम् सल्लक्ष्यते उपसर्गेण सह हम् उपसर्ग मकारः सम् उपसर्गेण सह यदा अस्ति चेत् तत्र अनुस्वारसन्धिः भवति। संलक्ष्यते पद अस्मिन् पदे एकमेव पदमस्ति चेत् अनुस्वारम् अनन्तरं अथवा सन्धिः न करणीया। सल्लक्ष्यते लकारं सल्लक्ष्यते तर्हि तोर्लि सन्धिः भवति। तोर्लि अस्तु, हि अग्नौ वशुद्धिः श्यामिकापि वा। अस्तु, इदानीं पदपरिचयं वयं प्राप्नुमः। कः करोति? सत्या भगिनी महोदय, करोतु। हरिः ओं महोदय। उपसर्ग उपयुज्य समये संलक्ष्यते, we cannot change whether no महोदय, संलक्ष्यते अपि एव न, संलक्ष्यते। संलक्ष्यते। we cannot say संलक्ष्यते। No, we cannot say sanlakshate, we cannot say samlakshate, it's always sanlakshate. Sanlakshate. Lakar, dvivaram. लकार Sanlakshate. अस्तु महोदय। अस्तु, इदानीं पदपरिचयं कोऽपि कारयति वा? सत्या भगिनी? प्रयत्नं करोमि महोदय। करोतु। अर्हन्ति क्रियापदं द्वयम्। अर्ह धातु क्रियापदम् इदानीं वदतु। क्रियापदम् अनन्तरं स्वीकुर्मः। क्रियापदम् अर्हन्ति दट् इस् सकर्मक धातु महोदय। सकर्मक धातु परस्मैपति प्रथम व्याकरणविषयान् अग्रे वयं पठामः। इदानीं केवलं विभक्ति तथा क्रियापदं चिनोतु। क्रियापदम् अर्हन्ति प्रथमा विभक्ति सन्तः सदसत् व्यक्ति हेतवः विशुद्धिः क्रिया प्रथमा विभक्ति। द्वितीया विभक्ति तं श्यामिका ओके श्यामिका प्रथमा विभक्ति and अपि वा अव्ययम् हेम्नः षष्ठी विभक्ति and तं द्वितीया विभक्ति श्रोतुं श्रु धातु तुमुन् प्रत्यय अर्हन्ति क्रियापदम् and सदसत् व्यक्ति अथवा अत्रापि क्रियापदम् अस्ति खलु संलक्ष्यते। तम् उपसर्गेण पूर्वक लक्ष् धातु कर्मणि प्रयोगः कर्मणि अग्नौ सप्तमी विभक्ति अग्नौ हि अव्ययम्। That's all महोदय। इदानीं अन्वयः कर्तुं शक्नोति वा? अन्वयक्रम पदद्वयम् अस्ति, तत्र अन्वयः भिन्नं कुर्वन्तु। सेपरेट् अन्वयं कुर्वन्तु। ओके, प्रथमपदस्य सेपरेट् भवेत्, द्वितीयपदस्य I will try महोदय, I don't know. Okay, you can try, definitely you will succeed. Okay, क्रियापदम् अर्हन्ति के अर्हन्ति सन्तः अर्हन्ति and सदसत् व्यक्ति हेतुमः
कीदृशाः सन्तः सदसत् व्यक्तिहेतवः and श्रोतुं कं श्रोतुं किं कर्तुम् इच्छति, किं किं कर्तुम् कर्तुम् अर्हन्ति, इच्छति किं कर्तुम् अर्हन्ति श्रोतुं कं कं अर्हन्ति। कं श्रोतुं तं श्रोतुं न एक निमिषम् किम् आदौ किं करणीयं, के क्रियापदं अर्हन्ति, सन्तः अर्हन्ति, कीदृशाः सन्तः अर्हन्ति, सदसद्व्यक्तिहेतवः सन्तः अर्हन्ति, किं कर्तुम् अर्हन्ति, श्रोतुम् अर्हन्ति, कं श्रोतुम् अर्हन्ति, तं श्रोतुम् अर्हन्ति। तम् इत्युक्ते प्रबन्धम्। अवगच्छन्ति वा? आम् महोदय। दीपक महोदय, भवान् वक्तुम् इच्छति वा? एकवारं पुनः वदतु। प्रथमपादस्य अन्वयः। आकांक्षा के अव्यय। आकांक्षा माध्यमेन वदतु। प्रथमपादस्य फर्स्ट लाइन। अर्हन्ति, के अर्हन्ति, सन्तः अर्हन्ति, कीदृशाः सन्तः अर्हन्ति, सद् असद् व्यक्तिहेतवः सन्तवः अर्हन्ति। सद् असद् व्यक्तिहेतवः सन्तः कम् अर्हन्ति, सद् असद् व्यक्तिहेतवः सन्तः किं कर्तुम् अर्हन्ति, सद् असद् व्यक्तिहेतवः सन्तः श्रोतुम् अर्हन्ति, सद् असद् व्यक्तिहेतवः सन्तः कथं श्रोतुम् अर्हन्ति, सद् असद् व्यक्तिहेतवः सन्तः तं श्रोतुम् अर्हन्ति। कथं किमर्थम् आगच्छति? कं श्रोतुम् अर्हन्ति। कम द्वितीया विभक्ति। कं श्रोतुम् अर्हन्ति, तं श्रोतुम् अर्हन्ति। तम् इत्युक्ते प्रबन्धं श्रोतुम् अर्हन्ति। सर्वे अवगन्तुं शक्नुवन्ति वा? क्लेशः अस्ति? न महोदय। इदानीं द्वितीयपङ्क्ति दक्ष भगिनी करोति वा अन्वयः? किम् अभवत्? श्रूयते भवान्? श्रूयते भगिनी, वदतु। हेम्नः संलक्ष्यते हि अग्नौ विशुद्धः श्यामिका अपि वा। संलक्ष्यते इति आकांक्षा माध्यमेन अन्वयः करणीयः। अच्छा, संलक्ष्यते इति सम उपसर्गेण सहित लक्ष्य धातु अर्थे परस्मरी पदे अस्ति। संलक्ष्यते क्रियापद अस्ति। इदानीं तो केवलं क्रियापदम् अस्ति। संलक्ष्यते क्रियापदं प्रश्नं पृच्छतु। तत् क्रियापदं क्रियापद अस्ति। संलक्ष्यते प्रथमा विभक्तौ कानि कानि पदानि सन्ति? इति प्रथमा अस्ति। हेम्ना इति षष्ठी एकवचने अस्ति। हि इति अव्यय अस्ति। अग्नौ इति सप्तमे विभक्ते अस्ति। इदानीं कथम् अन्वयः करणीयः? प्रश्नान् पृष्ट्वा करणीयः खलु? संलक्ष्यते कः संलक्ष्यते?
का कः का विशुद्धिः स्त्रीलिंग शब्द अच्छा स्त्रीलिंग शब्द अस्ति का संलक्ष्यते विशुद्धिः संलक्ष्यते पुनः कस्य कस्य विशुद्धिः न संलक्ष्यते पुनः पुनः का संलक्ष्यते श्यामिका अच्छा का संलक्ष्यते श्यामिका संलक्ष्यते संलक्ष्यते हम्म। कस्य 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 श्यामिका विशुद्धिः संलक्ष्यते हेम्नः श्यामिका विशुद्धिः संलक्ष्यते संलक्ष्यते उत्तमम् पुनः अग्नौ अग्नौ सप्तमी अस्ति सप्तमो कस्मिन् कस्मिन् न कस्मिन् अग्निः कस्मिन् कस्यां कस्मिन् अथवा कुत्र संलक्ष्यते कुत्र कस्मिन् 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 विशुद्धिः श्यामिका हेम्नः संलक्ष्यते अग्नौ विशुद्धिः श्यामिका हेम्नः अग्नौ अपि संलक्ष्यते संलक्ष्यते वा संलक्ष्यते वा न संलक्ष्यते वा इति प्रश्नः नास्ति अत्र वा श्यामिका अपि वा माने शुद्धिः वा अशुद्धिः वा विशुद्धिः वा श्यामिका इति अर्थः वा इति प्रश्नः नास्ति प्रश्नः नास्ति अथवा अथवा इत्युक्ते विशुद्धिः अथवा ये दुर्गुणाः अशुद्धयः सन्ति ते अग्नौ एव संलक्ष्यते अत्र सामान्यार्थः अस्माभिः पूर्वं दृष्टं यथा सुवर्णस्य सदोषत्वं वा निर्दोषत्वम् अग्नौ एव ज्ञायते एवं अत्र काव्ये अपि गुणदोष विवेककरणाय सन्तः एव अधिकारिणः न तु अन्ये जनाः महोदय एक संशयः किं अस्तु। भेदः सामान्यार्थक भावार्थक both are same or different महोदय what is the difference between सामान्यार्थः and भावार्थः it's once in an easier line and bhavartha goes to a more detailed explanation okay महोदय अत्र भावार्थः लिखितमस्ति गुणदोषभेदज्ञातारः ये जनाः गुणदोषभेद जानन्ति ये कर्तारः अत्र ज्ञातारः ये जानन्ति गुणदोषभेदज्ञातारः सहृदयाः एव एतं प्रबन्धं श्रोतुम् अर्हन्ति यथा अग्निः स्वर्णस्य शुद्धता अशुद्धतायाः प्रमाणं तथैव सहृदयाः अथवा सन्तः उत्तम मध्यम अवरकाव्यानां विवेचने अधिकारिणः भवन्ति whether the poem or the mahakavyam is of uttama quality or madhyama quality or inferior quality they only can judge the quality of the kavya महोदय अमर इति लोअर क्वांटिटी inferior अच्छा inferior medium and uttama महोदय श्यामिका is impurity and Vishuddhi is Shyamika purity. purity, yes. Vishuddhi is purity. Shyamika basically is some blackness. Oh, Blackness okay. comes with the addition of iron. Purity. Okay. So previously, iron was also added to the gold.
Correct. So when it was put in In the fire, fire, it used it to is come separate. as a black mark on the gold. Doshah, right? Doshah, It will be Shamika, impurity. impurity. किं कुत्र Purity. लिखितमस्ति? इति Just like the purity. I didn't get you. What are you trying to say? सोने का खोटा जो उत्पन्न होता है No, no, I told meaning, Mahodaya. Shamika ityukte doshah. Okay. Doshaha, impurity, avagunaha, depending on the situation. Right? Now English here meaning. it can be कि खोटा कितना खोटा है सोना हाँ हाँ, सोने में कितना fire- मिश्रित किया हुआ है वो अग्नि में डिपेंड करता है. डालने से ही पता चलता है. हाँ. So this work's worthiness can be determined by the wise men only, just like the purity of the gold can be known only when put in the fire. Okay. इदानीं चित्रणमाध्यमेन वयम् अन्वयः अस्माभिः कथं कृतम्? अर्हन्ति, के अर्हन्ति? सन्तः, कर्तारः के? सन्तः. कीदृशाः सन्तः? सत् असत् व्यक्तिहेतवः सन्तः अर्हन्ति. सहायकिताति श्रोतुं, किं कर्तुम् अर्हन्ति? श्रोतुम् अर्हन्ति. कं श्रोतुम् अर्हन्ति? तं श्रोतुम् अर्हन्ति. मम प्रबन्धं श्रोतुम् अर्हन्ति. अस्तु. पुनश्च अत्र संलक्ष्यते इति क्रियापदम् नमो अस्माभिः नमः. स्वीकृतम्. ये नमो. तम का क्या मतलब हुआ यहाँ पर? तम का मतलब है जो मैंने प्रबंध लिखा है वो. अच्छा, प्रबंध. ठीक ठीक, जी जी, धन्यवाद. संलक्ष्यते. इदानीं पश्यतु किं संलक्ष्यते. अत्र पश्यतु, अत्र ही, there is a he here only when putting into the fire. There is no other alternative. ही संलक्ष्यते. किं संलक्ष्यते? अत्र पश्यतु विशुद्धिः अथवा हेम्नः. हेम्नः विशुद्धिः अथवा श्यामिका. गुणः अथवा दोषः अपि अग्नौ संलक्ष्यते. तो न्यूमरल्स अत्र संख्या मया दीयते. हि हेम्नः विशुद्धिः वा श्यामिका अपि अग्नौ संलक्ष्यते. अस्तु. How we can determine the purity of gold? Only when put in the fire. अस्तु. इदानीम् अन्वयार्थः वयम् एकैकं पदानां परिचयं वयं प्राप्नुमः. सद्व्यक्तिहेतवः गुणदोषयोः विवेचनं ये कुर्वन्ति ते जनाः सन्तः सहृदयाः शुद्धमनाः. तं रघुवंश आख्यानं प्रबन्धं श्रोतुम् आकर्णयितुम् अर्हन्ति योग्याः भवन्ति. हि हेम्नः यथा हि स्वर्णस्य. अत्र निपात हि इति दीयते. Basically he doesn't have carry individual meaning, but here it is put to emphasize that only when it is put in fire. निश्चयार्थ हि इति निपातः प्रयुक्तः अस्ति अत्र. यथा हि स्वर्णस्य. हेम इति प्रथमा विभक्तौ हेमन् शब्द यथा नामन् शब्द अस्ति. हेम इति प्रथमा विभक्तौ हेम्नः षष्ठी विभक्तौ नपुंसकलिंग शब्द. विशुद्धिः निर्दोषत्वं सुवर्णस्य शुद्धता. श्यामिका अपि वा दोषः वा. अत्र लोहान्तरस्य मिश्रितत्वं. When iron is added to anything, it will just gets blackened. Copper, it may not be blackened, but when mixed with iron, it may blacken. So that is why it is श्यामिका इति पदस्य प्रयोगः. अग्नौ पावके. अग्नेः अनन्तरं नाम अस्ति पावकः.
संलक्ष्यते ज्ञायते, न अन्यत्र ज्ञायते, केवलम अग्नौ एव ज्ञायते। सत् असत् व्यक्ति हेतवः सन्तः तं श्रोतुम् अर्हन्ति। हेम्नः विशुद्धिः श्यामिका अपि वा अग्नौ संलक्ष्यते हि। अस्तु, इदानीं सदसत् व्यक्ति हेतवः समस्त पदमस्ति। हेतु इति उकारान्त पुल्लिंग शब्द प्रथमा विभक्ति बहुवचन। सत् च असत् च सदसति इतरेतर द्वंद्व समास। जगत शब्दवत् जगत जगति जगन्ति नपुंसकलिंगे सदसति सदसति सत् च असत् च इतरेतर द्वंद्व समास। सदसद् व्यक्तिः तदसदोः व्यक्तिः, व्यक्तिः इत्युक्ते विभागः पृथक्करणम्। सदसतोः व्यक्तिः षष्ठी तत्पुरुष समासः। सदसद् व्यक्ति हेतवः सदसद् व्यक्तेः हेतवः कर्तारः ये कर्ताः ये कर्तुं शक्नुवन्ति षष्ठी तत्पुरुष समासः। So when we are breaking down a particular samasta padam, we go by two by two by two. We take two padam at the same time, then add one, then add again one more, and go on adding the samasta padam. So first we took as sad sati, sat cha asat cha, sad sati. Then sad satoho vyaktihi, sad sad vyaktihi, sad sad vyakti hetavah, sad shakti vyaktehe hetavah. षष्ठी तत्पुरुष समासः। अवगम्यते वा? अवगम्यते न वा? अवगन्तुं शक्नुवन्ति सर्वे? आमाम् आं महोदय, अवगच्छति महोदय। आम्। अवगच्छति। व्यक्तिः इत्युक्ते भागः, पृथक्त्वेन प्रकाशीकरणम्, अभिव्यक्तिः, डिस्टिंक्शन, डिस्क्रिमिनेशन in English. सन्तः तकारांत सत् शब्द पुल्लिंग प्रथमा बहुवचन अस् धातोः शत्रु प्रत्यय। तम वदतु। तम तम शब्दस्य विवरणं धातु पुनः एकवारं। दकारान्त तद् धातुः धातुः अस्ति वा? धातु न हाँ। दकारांत सर्वनाम शब्दः सर्वनाम शब्दः पुल्लिंग अस्ति वा स्त्रीलिंग अस्ति? पुल्लिंग पुल्लिंग पुल्लिङ्ग। कः वदति? वदतु, सम्पूर्णं व्याख्यानं ददातु। तद् तद् इति शब्दस्य व्याख्यानं कथं करणीयं? व्याख्या कथं करणीया? पुल्लिंगी हम्म। द्वितीय एकवचन न? हाँ, मां न पृच्छतु, भवती एव वदतु। हाँ, पुल्लिंग द्वितीया सर्वनाम शब्द एकवचनम्। श्रोतुं, उषा भगिनी, श्रोतुं श्रोतुम शुद्ध और तम नहीं, ये किस टाइप का पद है आप बताइए। जी किस टाइप का पद है? कौन सा प्रत्यय यूज किया हुआ है इसमें? तुमन प्रत्यय क्या हुआ है? अव्ययम। हाँ, एक मिनट, आप उनको बोलने दीजिए प्लीज। हाँ हाँ, उषा जी बोलिए। तुमन प्रत्यय है उसमें और अव्यय है वो। हाँ, उत्तम। अव्यय क्यों हुआ? जब तुमुन प्रत्यय लगता है, त्वा प्रत्यय लगता है और लप लगता है तो अव्यय हो जाता है। अव्यय हो जाता है जी। ठीक है। श्रोतुम, श्रु धातु तुमुन प्रत्यय। अस्तु। हेम्नः, दक्षा भगिनी वदति वा? हेम्नः अन्तविभक्ति वचनम्। हेम्नः इति षष्ठी विभक्ते एकवचने अन्तः अन्तः किम्? शब्दान्तः किम्? हेम इति धातु अस्ति। हाँ, धातु कहाँ से ले आया बीच में? नाम पदम है।
नाम पदम। हाँ, हाँ, तो जिसकी विभक्ति चलती है वो तो धातु नहीं होती। हाँ, वो तो नाम पदम होता है। आमा। तब बताइए। एम इति नाम पदम षष्ठी एक वचने है। अस्ति। अच्छा, उसका अंत क्या हुआ बताइए। कौन सा अंत है? अकारांत है, आकारांत है, क्या है? हाँ, अकारांत है। अच्छा अजी, अदा अकारांत है तो उसकी राम शब्द भी अकारांत है, उसकी षष्ठी क्या है? राम शब्द की राम, रामश्च आता है। तो इसमें नहीं, ये तो ये भी अकारांत है, तो इसमें हेमत से आना चाहिए। नकारांत। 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 हाँ, हलंत। नकारांत है, नपुंसकलिंग नकारांत। शब्द है, षष्ठी नपुंसक। विभक्ति, एक वचन। हाँ, समझ में आया आपको? हाँ, हाँ। हेम्नः। नकार नपुंसकलिंगे अस्ति। अस्तु पंकजवली भगिनी, विशुद्धिः। एक मिनट जी, उसको अगर उसी तरह लिखा विशुद्धिः जाएगा तो सुवर्ण से बोल इकारांत सकते हैं उसको। स्त्रीलिंग। नहीं नहीं, आप स्वर्ण अलग शब्द है, हेम अलग शब्द है, हेमन शब्द अलग है, अच्छा, और सवर्ण स्वर्ण स्वर्ण शब्द अलग है। ओके, थैंक ये यू, उसके पर्यायवाची शब्द है। धन्यवाद। पर्यायवाची शब्द अस्ति। जी जी। सुवर्णस्य पर्यायवाची है न। हाँ हाँ, पंकजवली भगिनी कृपया वदतु। तदमेव विशुद्धिः विशुद्धिः। इत्युक्ते इकारान्त स्त्रीलिङ्गकः विशुद्धि शब्दः प्रथमा विभक्ति एकवचनम् उत्तम इट् इस् प्यूरिटि पवित्रता। उत्तम। इदानीं का वदति? हेमा अच्युता, सोरि ऐ एम् अनेबल् टु, अच्युतुनी महोदया किमपि वक्तुम् इच्छति वा? हेमा भगिनी, सरस्वती भगिनी, प्रयत्नं करोति वा? अस्तु। शोभा भगिनी। हाँ, हाँ, श्यामिका। शामिका आकारांत स्त्रीलिंग शब्द। हाँ हाँ हाँ, ध्यान से पहले फिर से बोलिए, पुनः एक बार। आकारांत। आकारांत। हाँ, आकारांत स्त्रीलिंग। हम्म, प्रथमा एक वचन। उत्तम। श्यामिका अपि, और अग्नि, अग्नौ लिखा है यहाँ, अग्नौ। अग्नि नहीं, इकारांत। अग्नि नहीं है, अपना अग्नौ है, उसको आपको बताना है। हाँ, मूल शब्द अग्नि हम्म इकारांत पुल्लिंग। हम्म। का अग्नौ विभक्ति? सप्तमी सप्तमी वचन। एक वचन सप्तमी एक उत्तम वचन। उत्तम। अत्र पश्यन्तु, अर्हन्ति अर्हपूजायाम् इति धातुः भ्वादिगणस्य परस्मैपदी सकर्मकः प्रथम पुरुष बहुवचनं लट् लकारे लटि संलक्ष्यते सम उपसर्गेण शः लक्ष्य दर्शनाङ्कनयोः इति धातुः सकर्मकात् कर्मणि आत्मनेपदिनः लटि प्रथम पुरुषः एकवचनम्। अस्तु, ये हमने एक श्लोक कंप्लीट कर लिया। एक वारं श्लोकस्य पारायणं कुर्मः। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामिकापि वा। इदानीं सः आरम्भं करोति। सः वदति, अस्मिन् वंशस्य अहं वर्णनं कर्तुं गच्छामि। इदानीं सः आरभते। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव। वैवस्वतः
विवस्वतः अपत्यं पुमान् वैवस्वतः नाम मनुः। सः कीदृशः आसीत्? मनीषिणां माननीयः, मानेतुं योग्यः। मनीषिणां, मनीषा अस्य अस्ति मनीषिन् शब्दः, तेषां माननीयः अस्ति आसीत्। अत्रस्य अर्थः महीक्षिताम् आद्यः प्रथमः। महीक्षितां, महीम् इत्युक्ते भूमिः, महीं क्षीयन्ते इति महीक्षितः। महीक्षिताम् आद्यः प्रथमः। ये राजानः वा ये पृथिव्यां निवसन्ति तेषाम् आद्यः मनुः आसीत्। कीदृशः? एका पुनः लघु उपमा ददाति सः। प्रणवश्छन्दसामिव। छन्दस् इत्युक्ते वेदं, वेदः। वेदानां प्रथमम् अक्षरं किं? प्रणवः इत्युक्ते ओङ्कारः। यथा वेदसां छन्दसां प्रथमः अक्षरः प्रणवः ओङ्कारः अस्ति, तादृशमेव महीक्षिताम् आद्यः वैवस्वतः मनुः आसीत्। सः मनुः मनीषिणां माननीयः अपि आसीत्। अवगच्छन्ति अर्थः? महीक्षिताम् इत्यर्थे किं भवान्? महीं क्षीयते, निवसति, पृथिव्यां निवसति अथवा राज्यं करोति। राज्यं करोति, निवसति, राज्यशासनं करोति। वैवस्वतः, विवस्वान् इत्युक्ते सूर्यः, तस्य वंशजः, साक्षात् पुत्रः भवेत् वा वंशजः भवेत्। मनुः वैवस्वतः माननीयः। मनीषिणां, मनीषा प्रज्ञा बुद्धिः अस्य अस्ति मनीषीन् शब्दः, तेषां माननीयः, मानेतुं योग्यः, माननीयः मनुः नाम वैवस्वतः आसीत्। सः कीदृशः आसीत्? महीक्षिताम् आद्यः प्रथमः। राजानः ते सर्वे सन्ति वा प्रजाः अपि, तेषां सर्वेषाम् आद्यः मनुः आसीत्। कीदृशः आद्यः आसीत्? प्रणवः छन्दसाम् इव। यथा वेदेषु वेदानाम् आदि अस्ति प्रणवः इत्युक्ते ओङ्कारः, प्रथमश्लोकः वा प्रथम अक्षरः अस्ति, तादृशमेव वैवस्वतः मनुः महीक्षिताम् आद्यः आसीत् इति अर्थः। अवगन्तुं शक्नुवन्ति वा सर्वे? यत्र कुत्रापि क्लेशः भवति चेत् कृपया पृच्छतु। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन् महीक्षितामाद्यः प्रणवश्छन्दसामिव इति श्लोकः। इदानीं पदच्छेदः सन्धिः विषये का वा वक्तुम् इच्छति? भुवनेश्वरी भगिनी तूष्णीं तिष्ठति एव एतावत् पर्यन्तं वदति वा? आं महोदय। हा, पुनः पदच्छेदं वा सन्धयः विषये बोधयतु। आम्। वैवस्वतः मनुः नाम माननीयः मनीषिणाम् आसीत् महीक्षितामाद्यः। महीक्षिताम् आद्यः। महीक्षिताम् आद्यः। अस्तु। प्रणवः छन्दसाम् इव। छन्दसाम् इव। पुनः एकवारं वदतु। वैवस्वतः मनुः नाम माननीयः मनीषिणाम् आसीत् महीक्षिताम् अद्यः प्रणवः महीक्षिताम् आद्यः प्रणवः छन्दसामिव। उत्तमं। सन्धिविषये वक्तुं शक्नोति वा?
आम् महोदय वैवस्वतः अत्र विसर्गस्य उत्वम् अनन्तरं गुणसन्धिः वैवस्वतो मनुः नाम विसर्गस्य रेपादेशः मनुर्नाम माननीयः अत्रापि विसर्गस्य उत्वं गुणसन्धिः माननीयो किमर्थम् उत्वं गुणसन्धिः वदति वा? विसर्गस्य उत्वम् अनन्तरं गुणसन्धिः कथम् अभूत्? केन कारणेन? अहं न जानामि महोदय। अन्य कोऽपि न, सा जानाति, सम्यक् जानाति। वदतु, चिन्तयतु, चिन्तित्वा न भवती या उक्तवती सम्यक् एव अस्ति, परन्तु सन्धिविषये अहं पृच्छामि। यद् भवती उक्तवती खलु, अत्र माननीयः मनीषिणां विसर्गस्य उत्वम् अनन्तरं गुणादेश शुद्धम् अस्ति, परन्तु उत्वं कथम् अभूत्? किमर्थम् उत्वं भवति? केन कारणेन उत्वं भवति? उत्वमादेशः तथा विसर्गस्य परे मृदुव्यञ्जनम् अस्ति। अस्तु, मृदुव्यञ्जनम् अस्ति चेत् तस्य विसर्गस्य उत्वम्। आम् महोदय, उत्वं भवति। वयं सन्धेः विषये जानीमः, पर केन कारणेन भवति वयं विस्मृतः भवामः खलु। आम् आम् महोदय, आम् आम् मृदुव्यञ्जन इति पदं स्मृतवती। Soft vowels, you can say, soft consonants. Yes. अस्तु। आसीत् महीक्षितामाद्यः आसीत् अत्र नकारः अन्य कोऽपि मा वदतु कृपया। तत्रापि आसीत् अनन्तरं महीक्षिताम् ध्यानेन पश्यतु, किं परिवर्तनं किम् आसीत् अत्र पश्यतु, कस्य किं परिवर्तनं भवति? न महोदय, No, just try to identify what letter is changing. आसीत् हलन्त तकारं तकारस्य नकारः आदेशः भवति खलु। नकारः आदेशः भवति। केन कारणेन नकार आदेशः? अत्रापि पञ्चम वर्णः अस्ति, मकार। अस्तु अस्तु महोदय। इदानीं सन्धिः मनसि आगच्छति खलु। परसवर्ण अनुनासिकसन्धिः। अनुनासिकसन्धिः, अस्तु महोदय। अनुनासिक आसीन् महीक्षिताम्, इदानीम् आद्यः, इदानीं संयोजनमेव। इदानीं प्रणवश्छन्दसामिव। प्रणवः छन्दसामिव। अत्र विसर्गस्य सकारादेशः अनन्तरं श्रुत्व। उत्तमं, छन्दसामिव, उत्तमं, धन्यवादः भगिनी। धन्यवादः। अत्र पश्यन्तु, वैवस्वतः प्लस् मनुः, विसर्गस्य उत्वम् अनन्तरं गुणादेशः। माननीयः प्लस् मनीषिणां, विसर्गस्य उत्वम् अनन्तरं गुणादेशः। मनुर्नाम, मनुः अधिकं नाम, विसर्गस्य रेफादेशः। आसीन् महीक्षिताम्, आसीत् अनन्तरं महीक्षिताम्, अनुनासिकसन्धिः। आद्यः अनन्तरं प्रणवः, आद्यः प्रणवः, विसर्गस्य उपद्मानीयः। प्रणवश्छन्दसाम् इव, प्रणवः अनन्तरम् अधिकं छन्दसाम्, विसर्गस्य सकारः अनन्तरं श्रुत्वम्। अस्मिन् कोऽपि सन्देहः अस्ति वा? अस्ति वा? प्रणवः अहं सम्यक् न जाने। उपधानीय उपध्मानीय विसर्ग के बाद में यदा ककार खकार आगच्छति अथवा पकार फकार आगच्छति चेत् जिह्वामूलीय भवति। ककार खकार परे जिह्वामूलीय भवति, विसर्गस्य परे पकार तथा
फकार आगच्छति चेत् उपधमानीय भवति. So there is no apparent change in the look of the shabdas, but the pronunciation will change. Pranavash chandasamiva, pranavav chandasamiva. Atra to shutva asti adyaf pranavah, adyaf pranavah. Fakaras shruyate atra. Generally, अस्माभिः किं कर्तव्यं, यथा जिह्वामूलीयः अस्ति, ककार खकारः अस्ति, अथवा उपधमानीयः सन्धिः अस्ति, तत्र द्वितीय अक्षरं कथं तस्य उच्चारणं भवेत्, तादृशमेव अस्माभिः तस्य उच्चारणं करणीयं. यथा आद्यः अधिकं प्रणवः, पकार अनन्तरं फकार, आद्यः प्रणवः, आद्यः प्रणवः. अस्तु. सर्वे सामान्यार्थ अवगन्तुं शक्नुवन्ति. सूर्यपुत्रः वैवस्वतः नामकः मनुः तद्वंशस्य आद्यः राजा आसीत्. यथा प्रणवः वेदानाम् आद्यः भवति. प्रणवः इत्युक्ते ओङ्कारः. सूर्यपुत्रः वैवस्वतः मनुः वेदानां प्रणवः इव राज्ञाम् आद्यः आसीत्. The very short meaning, Raghuvamsha begins with the Vaivaswata Manu, who was the son of Lord Surya and greatest among the kings and knowledgeable person. Manishinam Adyaha Mananiya Manishinam. इदानीं वाक्य नमो नमः महोदय, प्रश्नः अस्ति. वदतु. आद्यः आदौ अपि एकं पदम् अस्ति. आद्यः आद्यौ रिलेटेड अस्ति वा? आदौ आदौ तस्य तो आद्यः आदौ आद्यः इत्युक्ते बहुवचन भवति खलु. आदयः भवति तत्र. आदयः भवति. आदि आदौ आदयः. आदौ प्रार्थनां करोमि is in the beginning. Seventh vibhakti. आदौ is सप्तमी विभक्ति. Saptami also. Here it is आद्यः. First. ओ प्रातिपदिकं भिन्नः भवति वा? प्राणि भिन्न अस्ति महोदय. आदि धन्यवादः महोदय. बहुवचनं. It is like something being yogya. Ade sthatum yogyah adyah. वाक्य विश्लेषणं तथा विभक्तिः. इदानीं एकेकानां पदानां परिचयं वयं कुर्मः. वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन् महिषितामाद्यः प्रणवश् छन्दसामिव. का वदति? सुन्दरेश महोदय, भवान् वक्तुम् इच्छति वा? तेजल भगिनी. अस्तु. अन्नपूर्णा भगिनी वक्तुं शक्नोति वा? महोदय, किं पदच्छेद पदपरिचयं करणीयम्. अत्र क्रियापदं किं, तत्र विभक्तयः का ते करोमि महोदय. वैवस्वतो वैवस्वतः, तत्र प्रथमा एकवचनमस्ति. व्याकरणंशः न, केवलम् अस्मिन् श्लोके क्रियापदं किं, तत्र विभक्तेः प्रदर्शनम्. वैवस्वतः मनुः नाम माननीयः मनीषिणाम् आसीत् महीक्षिताम् आद्यः प्रणवः छन्दसाम् इव. अत्र क्रियापदम् आसीत् अस्ति. आसीत् अस् धातोः अनन्तरं वयं पश्यामः. अनन्तरम् आसीत् इति क्रियापदम्. इदानीं प्रथमा विभक्तौ कानि प्रथमा विभक्ति वैवस्वतः मनुः
माननीयः आद्यः प्रणवः उत्तमं तत् तद्वत् द्वितीय तु इदानीं नास्ति मनु नाम नाम्य इव अव्ययम् अस्ति मनीषिणां षष्ठी बहुवचनं महीक्षिताम् अपि षष्ठी बहुवचनं छन्दसाम् अपि षष्ठी बहुवचनं उत्तमं नाम नाम एव अव्ययम् उत्तमं धन्यवादः इदानीम् अन्वयः कः करोति कथं करणीयं भवान् सर्वे ज्ञातुं शक्नुवन्ति खलु अत्र पश्यन्तु क्रियापदम् आसीत् अत्र पश्यन्तु चित्रमाध्यमेन वयं प्रयत्नं कुर्मः आसीत् कः आसीत् मनुः आसीत् मनुः आसीत् प्रथमम् आदौ किं करणीयम् एकमेकं कृत्वा वयं तस्य विशेषणानि सन्ति खलु विशेषणानि आदौ वयं स्थापयामः मनीषिणां माननीयः वैवस्वतः नाम मनुः आसीत् पुनः कीदृशः छन्दसां प्रणवः इव आद्यः महीक्षिताम् आद्यः आसीत् so one more time मनीषिणां माननीयः वैवस्वतः नाम मनुः छन्दसां प्रणवः इव महीक्षिताम् आसीत् आद्यः आसीत् अवगम्यते खलु कः आसीत् वैवस्वतः नाम मनुः आसीत् कीदृशः आसीत् माननीयः आसीत् केषां माननीयः मनीषिणां माननीयः पुनः कीदृशः आद्यः केषाम् आद्यः महीक्षिताम् आद्यः कः इव छन्दसां प्रणवः इव अथवा केवलं प्रणवः इव केषां प्रणवः छन्दसां प्रणवः इव वैवस्वतः नाम मनुः आसीत् अवगन्तुं शक्नुवन्ति खलु व्याकरणंशाः समासश्च मनीषिणां नकारान्त मनीषिन् शब्दः पुल्लिङ्ग षष्ठी बहुवचनं मनीषिन् कथं भवति मनसः ईशा मनीषा ईश धातु प्लस क प्रत्यय प्लस टाप प्रत्यय सो मनीषा इज a स्त्रीलिंग शब्द मनीषा नाउ मनीषिणः अस्य पदविभागः कथं कुर्मः मनीषा येषाम् अस्ति इति मनीषिन् तेषां मनीषिणः मनीषिणां माननीयः इदानीम् अत्र इष् गतौ इति गत्यर्थक धातु बुद्ध्यर्थके अपि भवति मनः व्यापारयन्ति टू अप्लाई देयर माइंड्स व्हेन यू आर सेइंग व्यापारयन्ति बुद्धिमन्तः इति इदानीं माननीयः मान पूजायां धातु प्लस अनीयर प्रत्ययः माननीयः अकारांत पुल्लिंग प्रथमा एकवचनम् वैवस्वतः विवस्वतः पत्यं पुमान् तद्धितान्त शब्द विवस्वान् इत्युक्ते सूर्यः अकारांत पुल्लिंग तकारांत पुल्लिंग शब्द वैवस्वत शब्दः प्रथमा एकवचनम् महीक्षितां महीं क्षियन्ति इति तेषां क्षियन्ति निवसन्ति उपपद समासः क्षि धातोः अर्थत्रयम् अस्ति क्षि क्षये क्षयति क्षि हिंसायां क्षिणोति क्षि निवासगत्यो क्षियति
अत्र निवासगत्योः इति अर्थः अस्माभिः स्वीकर्तव्यम्. So there are three different meanings of kshi dhatu: to kshaya, to diminish gradually, and hinsayam, it is cruelty or whatever, destruction, and kshi nivas gatayo, so to stay, what to vasati in that artha. Atra kshi nivas gatyoh kshiyati vasati asyam iti kshiyanti. महिक्षितां तकारांत पुलिंग महिक्षित शब्दः षष्ठी बहुवचनम. So there are some different difficult words are there. So we are, if you don't recognize, we can again repeat the same. Manuhu yamaha agnehe ete महिक्षिन्तः. महि इत्युक्ते भूमिः. महोदय, भवान् माननीयः इत्युक्ते इट् इस् नामपदं किल? Aniya pratyaya, when you are adding an aniya pratyaya, it all becomes a nam padam, krudanta shabda. अस्तु महोदय. हाँ, भवान् किमपि वक्तुम् इच्छति वा दीपक महोदय? क्षि धातोः त्रयः अर्थाः अस्तु, परन्तु गणः एकः अस्ति वा? न, भिन्न भिन्न भिद्यते, परन्तु क्षि तु एकमेव श्रूयते, अतः मया लिखितमस्ति. धातुत्रयम् अस्ति, डिफरेंट मीनिंग्स, क्षीयति, क्षीणोति, क्षयति. गण भिद्यते. इदानीं मनसि नास्ति, मया गण भिन्न अस्ति. अस्तु, अत्र पश्यतु, रूपे अपि भेदः अस्ति. क्षयति, क्षीणोति, क्षीयति, रूपे अपि भेदः अस्ति. अस्तु, महि इत्युक्ते भूमिः. इदानीं मनुः उकारान्त पुल्लिंग शब्द प्रथमा विभक्ति एकवचनम्. आद्यः अकारान्त पुल्लिंग प्रथमा एकवचनम्. आदौ भव इत्युक्ते आद्यः तद्धितान्त शब्दः. यथा दन्ते भवः दन्त्यः, तालोः भवः तालव्यः, तादृशम् आदौ भवः आद्यः यत् प्रत्ययः. प्रणवः अकारान्त पुल्लिंग प्रथमा एकवचन, प्र उपसर्गेण सह नु धातु अनन्तरम् अप प्रत्यय प्लस अणत्वम्. पवित्र अक्षरः ओंकारः. छन्दसां सकारान्त नपुंसकलिंग षष्ठी विभक्ति बहुवचनम्. छन्दसाम् इत्युक्ते वेदानां. छन्दस् इत्युक्ते वेदः. आसीत् अस भूमि धातु लंग लकार प्रथम पुरुष एक वचनम, परस्मैपदी धातुः. संदेहः अस्ति वा कुत्रापि? महोदय, प्रणवः इत्युक्ते नु, कैन यू जस्ट एक्सप्लेन महोदय? विवरणं कर्तुं प्र शक्यते वा? उपसर्ग नु धातु अप प्रत्ययः. नु इत्युक्ते किं महोदय? नु इत्युक्ते मयापि द्रष्टव्यं भवति, मया तु लिखितमेव. एकनिमिषं, चिन्ता मास्तु महोदय. एतादृशं न, एकनिमिषं. स्तवने, टू प्रेज, स्तुति करना. प्रणवः अस्तु महोदय. नु ऐ एम हियरिंग फर्स्ट टाइम महोदय. ओके. बहवः शब्दाः सन्ति यत् वयं प्रथमं वारम् एव शृणुमः. कारणं किम्? अस्माकं कोशः विशालः नास्ति खलु. इदानीं वयं लघु लघु पदानाम् एव अध्ययनं कृतं, परन्तु इदानीं यदा वयं साहित्यस्य अभ्यासं कुर्मः तस्मात् अस्माकं कोशः अपि वर्धते. महोदय, सत्यं, धन्यवादः महोदय. पुनः एकवारं शब्दानां पदानाम् एकवारं वर्णनं करोमि. मनीषिणां, मनीषी, मनीषा इत्युक्ते बुद्धिः, प्रज्ञा. मनीषा अस्याम् अस्ति वा एषाम् अस्ति. मनीषीन्
बहुवचनं मनीषिणः, तेषां, मनीषिणां। तो प्रज्ञावान, प्रज्ञावन्तः, तेषां, बुद्धिमन्तः, तेषां। माननीयः, मान धातु प्लस अनीयर प्रत्ययः, माननीय, मानेतुं योग्यः। वैवस्वतः, विवस्वतः अपत्यं पुमान्, विवस्वत इत्युक्ते सूर्यः, विवस्वत् इति तकारान्त शब्द। विवस्वान् प्रथमा विभक्तौ एकवचनं सूर्यः, तस्य पुत्रः वैवस्वत्, वैवस्वत् तस्य षष्ठी विभक्ति वैवस्वत, विवस्वतः अपत्यं पुमान्, वैवस्वतः। पुल्लिंग प्रथमा विभक्ति एकवचनं। महिक्षितां, महीं, महीम् इत्युक्ते पृथ्वी, भूमिं, महीं क्षीयन्ति इति, तेषां निवसन्ति वा राज्यभारं कुर्वन्ति, तेषाम् आद्यः, निवसन्ति। मनुः महिक्षितः, आदौ ये आसन् तेषां नामः मनुः, यमः, अग्निः, महिक्षितान्, महिक्षिन्तः सन्ति। इदानीं मनुः इति उकारान्त शब्दः, आद्यः इति अकारान्त पुल्लिंग तद्धितान्त शब्दः, आदौ भव, भवः तद्धितान्त यत् प्रत्यय। प्रणवः अकारान्त पुल्लिंग शब्द यथा पूर्वं लिखितमस्ति, प्र उपसर्गेण सह नु धातु तथा अप इति प्रत्ययः। पवित्र अक्षरः ओंकारः इति। छन्दसां, सकारान्त नपुंसकलिंग षष्ठी एक बहुवचनं, छन्दसाम्। इव इति अव्ययम्। आसीत्, असभुवि धातु, लङ् लकार प्रथम पुरुष एक वचनं, परस्मैपदी धातुः। अस्तु, अग्रे सरितुम् इच्छति वा वयं स्थगयामः? स्थगयामः महोदय। शिवरात्रिः।